वर्णाम् हरिणीम् सुवर्णरजतस्रजा चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह ताम् महावह जातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् विन्देयङ्गामश्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रबोधिनी श्रियम् देवीमुपह्वये श्रीर्मा देवीर्जुषताम् ताम् सोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्ती पद्मे स्थिताम् पद्मवर्णाम् तामिहो बह्ये श्रियम् चन्द्राम् प्रभासाम् यशसाज्वलम् ते श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमेम् शरणमहम् प्रपद्ये अलक्ष्मीर्मेणश्यताम् त्वाम् वृणे नित्यवर्णेतपसोऽधिजातो वनस्पतिस्तव वृक्षोऽस विल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्यालक्ष्मीः उपैतुमाम् देवसकः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन्कीर्तिमृद्यम् ददातु मे श्रोक्तिपासामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान् निर्नुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करिषिणी ईश्वरे गुम् सर्वभूतानाम् तामिहो पक्वये श्रियम् मनसः काममाकोतिम् वाचः सत्यमशीमहि पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमाम् श्रियम् वासय मे कुले मातरम् पद्ममालिनी आपः सृजन्तु मे गृहे नि च देवीम् मातरम् श्रियन् भासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् सुवर्णाम् देवमालिनी सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह आर्द्राम् यःकरिणीम् यष्टिम् पिङ्गलाम् पद्ममालिनी चन्द्राम् लक्ष्मीं लक्ष्मीम् जातवेदो महाभह ताम् महाबहजातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् प्रभूतम् गावो दास्योश्वान् विन्देयम् पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि नो लक्ष्मीः प्रचोदयात् हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह ताम् महावह जातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् पुरुशानहं पुरुषानहम् अश्वपूर्वाङ्गथमध्याम् हस्तिनादप्रबोधिनी